श्रीमात्रे नमः। भवानि स्तोतुं त्वां प्रभवति चतुर्भिर्नवदनैः प्रजानामीशानः त्रिपुरमतनः पञ्चभिरपि न षड्भिः सेनानीर्दशशतमुखैरप्यहिपतिः तदान्येषां केषां कथय कथमस्मिन्नवसरः। घृतक्षीरद्राक्षा मधुमधुरिमा खैरपि पदैः विशिष्यानाख्येयो भवति रसनामात्रविषयः। तथा ते सौन्दर्यं परमशिवदृङ्मात्रविषयः कथं कारं ब्रूमः सकलनिगमागोचरगुणे। मुखे ते ताम्बूलं नयनयुगले कज्जलकला ललाटे काश्मीरं विलसति गले मौक्तिकलता स्फुरत्काञ्चीशाटी पृथुकटितटे हाटकमयी भजामि त्वां गौरीं नगपतिकिशोरीमविरतं। विराजन्मन्दार द्रुमकुसुमहारस्तनतटी नदद्वीणानाद श्रवणविलसत्कुण्डलगुणा नताङ्गी मातङ्गी रुचिरगतिभङ्गी भगवती सती शम्भोरम्भोरुह चटुलचक्षुर्विजयते। नवीनार्कभ्राजन् मणिकनकभूषापरिकरैः वृताङ्गी सारङ्गी रुचिरनयनाङ्गी कृतशिवा तटित्पीता पीताम्बरललितमञ्जीरसुभगा ममापर्णा पूर्णा निरवधिसुखैरस्तु सुमुखी। हिमाद्रे सम्भूता सुललितकरैः पल्लवयुता सुपुष्पा मुक्ताभिर्भ्रमरकलिता चालकभरैः कृतस्थाणुस्थाना कुचफलनता सूक्तिसरसा रुजां हन्त्री गन्त्री विलसति चिदानन्दलतिका। सपर्णामाकीर्णां कतिपयगुणैः सादरमिह श्रयन्त्यन्ये वल्लीं मम तु मतिरेवं विलसति। अपर्णैका सेव्या जगति सकलैर्यत्परिवृतः पुराणोऽपि स्थाणुः फलति किल कैवल्यपदवीं। विधात्री धर्माणां त्वमसि सकलाम्नाय जननी त्वमर्थानां मूलं धनधनमनीयङ्घ्रिकमले त्वमादिः कामानां जननि कृतकन्दर्पविजये सतां मुक्तेर्बीजं त्वमसि परमब्रह्ममहिषी। प्रभूता भक्तिस्ते यदपि न ममालोलमनसः त्वया तु श्रीमत्या सदयमवलोक्योऽहमधुना। पयोदः पानीयं दिशति मधुरं चातकमुखे वृषं शङ्खे कैर्वा विधिभिरनुनीता मम मतिः। कृपापाङ्गालोकं वितरतरसा साधुचरिते न ते युक्तोपेक्षा मयि शरणदीक्षामुपगते। न चेदिष्टं दद्याद् अनुपदमहो कल्पलतिका विशेषसामान्यैः कथमितरवल्ली परिकरैः। महान्तं विश्वासं तव चरणपङ्केरुहयुगे निधायान्यन्नैव श्रितमिह मया दैवतमुमे। तथापि त्वच्चेतो यदि मयि न जायेत सदयं निरालम्बोलम्बोदरजननि खम्यामि शरणम्। अयस्पर्शे लग्नं सपदि लभते हेमपदवीं यथा रत्यापातः शुचि भवति गङ्गौघमिलितं तथा तत्तत्पापैः अतिमलिनमन्तर्मम यदि त्वयि प्रेम्णासक्तं कथमिव न जायेत विमलम्। त्वधन्यस्मादिच्छा विषयफललाभे न नियमः त्वमर्थानामिच्छाधिकमपि समर्था वितरणे। इति प्राहुः प्राञ्चः कमलभवनाद्यास्त्वयि मनः त्वदासक्तं नक्तं दिवम् उचितमीशानि कुरु तत्। स्फुरन्नानारत्न स्फटिकमयभित्ति प्रतिफलद् त्वदाकारं चञ्च चषदरकला सौधशिखरं मुकुन्द ब्रह्मेन्द्र प्रभृतिपरिवारं विजयते तवागारं रम्यं त्रिभुवनमहाराजगृहिणी। निवासः कैलासे विधिशतमखाद्य स्तुतिकराः कुटुम्बं त्रैलोक्यं कृतकरपुटसिद्धिनिकरः। महेशः प्राणेशः तदवनिधराधीशतनये न ते सौभाग्यस्य क्वचिदपि मनागस्ति तुलना। वृषो वृद्धो यानं विषमशनमाशा निवसनं श्मशानं क्रीडाभूर्भुजगनिवहो भूषणविधिः। समग्रा सामग्री जगति विदितैव स्मररिपोः यदेतस्यैश्वर्यं तव जननि सौभाग्यमहिमा। अशेषब्रह्माण्ड प्रलयविधिनैसर्गिकमतिः श्मशानेष्वासीनः कृतभसितलेपः पशुपतिः। ददौ कण्ठे हालाहलमखिलभूगोलकृपया भवत्या सङ्गत्याः फलमिति च कल्याणि कलये। त्वदीयं सौन्दर्यं निरतिशयमालोक्य परया भियैवासीद्गङ्गा जलमयतनुशैलतनये। तदेतस्यास्तस्माद् वदनकमलं वीक्ष्य कृपया प्रतिष्ठामातन्वन्। निजशिरसि वासेन गिरिशः। विशालश्रीखण्ड द्रवमृगमधाकीर्णगुसृण प्रसूनव्यामिश्रं भगवति तवाभ्यङ्गसलिलं समादाय स्रष्टा चलितपदपांसोन्निजकरैः समाधत्ते सृष्टिं विबुधपुरपङ्केरुहदृशां। वसन्ते सानन्दे कुसुमितलताभिः परिवृते स्फुरन्नानापद्मे सरसि कलहंसालिसुभगे सखीभिः खेलन्तीं मलयपवनान्दोलितजले स्मरेद्यस्त्वां तस्य ज्वरजनितपीडापसरति। इति श्रीमच्छङ्करभगवतः कृतौ आनन्दलहरी स्तोत्रं सम्पूर्णम्।